इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। भारतेन मार्शलद्वीपैः सह चतस्रीणां सामुदायिक विकास परियोजनानां क्रियान्वयनार्थं ज्ञापनपत्रे हस्ताक्षराणि विहितानि। श्री केपी शर्मा ओली वर्यः चतुर्थवारं नेपालस्य प्रधानमन्त्रित्वेन शपथवचनं स्वीकृतवान्। गृहमन्त्रिणा अमितशाहेन अद्य असम गुजरातोत्तर प्रदेश राज्याणां मुख्यमन्त्रिभिः सह संवादः कृतः। सहैव राज्येषु जलप्लवस्य स्थितिः समीक्षिता। अपि च मियामी नगरस्य हार्ड रॉक क्रीडाङ्गणे कोलम्बिया देशं 1-0 इत्यन्तरालेन पराजित्य अर्जेन्टीना देशः क्रमशः द्वितीयं कोपा अमेरिका चैम्पियनशिप इति प्रतियोगितां जितवान्। अथ वार्ताः विस्तरेण। विदेशमन्त्री डॉक्टर एस जयशंकरः अवदत् यत् भारतस्य मार्शलद्वीपस्य च मैत्रीपूर्ण द्विपक्षीय सम्बन्धस्य दीर्घः इतिहासः वर्तते, यस्य विस्तारः वर्षैः नितरां जायते। मार्शलद्वीपेषु चतस्रीणां सामुदायिक विकास परियोजनानां क्रियान्वयनार्थं ज्ञापनपत्रे हस्ताक्षरस्य अवसरे भाषमाणः डॉक्टर जयशंकरः अवदत् यत् प्रशान्तसागरे ये द्वीपाः सन्ति ते लघुद्वीपाः न अपितु बृहत् समुद्रदेशाः सन्ति। सः अवदत् यत् प्रशान्तद्वीपानां स्थायि विकासस्य अन्वेषणे तेषां समर्थनं भारतं दायित्वं मन्यन्ते। सः एवमपि अवदत् यत् ऋतुपरिवर्तनं, प्राकृतिकविपदः, दरिद्रता निवारणं, स्वास्थ्यसेवा च सामान्यानि आह्वानानि सन्ति, येषां समाधानं भारतेन मार्शलद्वीपेन च मिलित्वा करणीयम्। अस्मिन् विषये प्रशान्तद्वीपानां सहयोगित्वं भारतस्य सौभाग्यं वर्तते इति तेन प्रतिपादितम्। श्री केपी शर्मा ओली वर्यः चतुर्थवारं नेपालस्य प्रधानमन्त्रित्वेन शपथवचनं स्वीकृतवान्। राष्ट्रपतिना रामचन्द्र पौडेल वर्येण अद्य राष्ट्रपति भवनस्य मुख्यभवने शीतलनिवासे श्री ओली वर्याय पदस्य गोपनीयतायाश्च शपथवचनं ग्राहितम्। सहैव राष्ट्रपतिना नवनियुक्तेभ्यः 21 मन्त्रिभ्यः अपि पदगोपनीयतयोः शपथवचनं ग्राहितम्। ओलीवर्यस्य नेतृत्वभूते मन्त्रिमण्डले अधुना NCUML, जनता समाजवादी पार्टी, लोकतान्त्रिक समाजवादी पार्टी इत्येतेषां दलानाम् अपि मन्त्रिणः सम्मिलिताः सन्ति। नेपाल कांग्रेस दलस्य प्रकाशमान सिंहः, CPN-UML दलस्य विष्णुप्रसाद पौडेलश्च उपप्रधानमन्त्रिणौ चितौ। गृहमन्त्रिणा अमितशाहेन अद्य असम गुजरात उत्तर प्रदेश राज्याणां मुख्यमन्त्रिभिः सह संवादः कृतः। सहैव राज्येषु जलप्लवस्य स्थितिः अपि समीक्षिता। श्री शाहेन एतेषु राज्येषु जलस्तर वृद्धि विषयिकी सूचना गृहीता। सहैव तेन राज्येभ्यः यथासम्भवं साहाय्यम् उपलब्धं कारयितुम् आश्वासनम् अपि प्रदत्तम्। भगवतः जगन्नाथस्य, तस्याग्रजस्य भगवतः बलभद्रस्य, तस्य भगिन्याः भगवत्याः सुभद्रायाश्च भगवतः सुदर्शनस्य च विश्वप्रसिद्ध बहुधा यात्रोत्सवः अद्य ओडिशायाः पवित्रनगरे पुर्यां समायोज्यते। अद्य प्रातरारभ्य एव लक्षाधिकाः श्रद्धालवः भगवतः आशीर्वचांसि समवाप्तुं बहुधा यात्रां च द्रष्टुं पुर्यां समागताः सन्ति। अवधेयं यत् इयं यात्रा भगवतः जगन्नाथस्य, तस्य भ्रातृभगिनीनां च गुण्डिच्चा देवालयात् श्रीमन्दिरं प्रति प्रत्यागमनस्य प्रतीकत्वेन आयोज्यते। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। संयुक्तराज्य अमेरिकायाः राष्ट्रपतिना जो बाइडेन इत्यनेन उक्तं यत् तस्य रिपब्लिकन दलस्य प्रतिद्वन्द्विना डोनाल्ड ट्रम्प इत्यनेन च अमेरिकायाः नागरिकाः संघटिताः भूत्वा राजनीतिक विभाजनोन्मूलनं कर्तुं समाहूताः। श्री ट्रम्पः अकथयत् यत् रिपब्लिकन राष्ट्रिय सम्मेलने तस्य आगामि भाषणं राष्ट्रपति बाइडेनस्य आलोचनां विहाय राष्ट्रिय ऐक्यम् इति विषये केन्द्रितं भविष्यति।
राष्ट्रपतिना जो बाइडेनेन पेन्सिल्वेनियायाः जनसभायां सुरक्षोपायानाम् एकं स्वतन्त्र मूल्यांकनम् अपि समारब्धम्, यत्र पूर्वराष्ट्रपतिनः डोनाल्ड ट्रम्प इत्यस्य हत्याप्रयासः कृतः आसीत्। श्री ट्रम्पः गुरुवासरे रिपब्लिकन पार्टी इति दलस्य राष्ट्रिय सम्मेलने भाषमाणः आसीत्। ऋतुविज्ञान विभागेन अद्य उत्तराखण्डस्य पूर्वीयोत्तरप्रदेशस्य पूर्वीय राजस्थानस्य च विभिन्न क्षेत्रेषु वृष्टेः संभावना प्रकटिता। ऋतुविज्ञान विभागेन अद्य हरियाणा उत्तरप्रदेश राज्ययोः दिल्ली नगरस्य च केषुचित् क्षेत्रेषु झञ्झावातेन सह मध्यमवृष्टेः अनुमानं कृतमस्ति। कौशल विकास उद्यम मंत्री श्री जयंत चौधरी इत्यनेन उक्तं यत् कौशल भारत योजनायाः अन्तर्गतम् अद्य प्रभृति 1 कोटिभ्यः 46 लक्षोत्तरैककोटितोऽपि अधिकाः जनाः कौशल प्रशिक्षणं प्राप्तवन्तः। अद्य नवदिल्ली नगरे विश्व युव कौशल दिवसस्य कार्यक्रमं सम्बोधयन् श्री चौधरी अवदत् यत् भारतस्य कौशल विकासस्य उद्यमशीलतायाश्च क्षेत्रे इयं काचित् विशेष यात्रा अस्ति, यतोहि 10 वर्षाणि पूर्वमेव पृथक् मन्त्रालयस्य अस्य संघटनं जातमासीत्। सः अवदत् विगत 10 वर्षैः प्राप्ताभ्यः उपलब्धिभ्यः प्राप्तानुभवेन मन्त्रालयः इतोपि अधिकाः समावेशी योजनाः क्रियान्विताः करिष्यति, याभिः 47-उत्तर-2000 वर्षं यावत् अयं विकसित राष्ट्ररूपेण भारतस्य यात्रायां योगदानं दातुं शक्नुयादिति। तेन उक्तं यत् कौशल भारत योजनायाः अन्तर्गतम् अद्य प्रभृति 46 लक्षोत्तरैककोटितोऽपि अधिकाः जनाः कौशल प्रशिक्षणं प्राप्तवन्तः सन्ति। अस्मिन् अवसरे श्री चौधरी कौशल विकास प्रशिक्षणं कृतवद्भिः युवभिः सह संवादं कृतवान्, प्रशिक्षकान् अपि अभिनन्दितवानिति। भारतीय कृषि संशोधन परिषदः 2 दिनात्मकः स्थापना प्रौद्योगिकी दिवसः अद्य नवदिल्ली नगरे समारब्धः। अद्य प्रथमदिने विद्यालयस्य छात्राः कृषि विषये तत्सम्बद्ध प्रौद्योगिकी विषये च ज्ञानं प्राप्तुम् आमन्त्रिताः आसन्। अस्मिन् अवसरे कृषि नवीनता प्रौद्योगिकीनाम् आधारेण आयोजिता प्रदर्शनी अपि छात्राः दृष्टवन्तः। केन्द्रीय कृषि तथा कृषक कल्याण मंत्री शिवराज सिंह चौहानः ह्यः कृषि कृषक कल्याण राज्य मंत्री भगीरथ चौधरी एवं च रामनाथ ठाकुरस्य उपस्थित्यां स्थापना दिवसस्य आयोजनम् आधिकारिकरूपेण श्वः उद्घाटयिष्यते। अद्य एकस्मिन् पत्रकार सम्मेलने सचिवः DGICAR इत्यस्य हिमांशुः पाठक च परिषदः 100 दिवसाः 100 प्रकाराः 100 दिवसाः 100 प्रौद्योगिक्यः 1 वैज्ञानिकः 1 उत्पादः इति विषये चर्चां कृतवानिति। लद्दाख नगरे ह्यः द्रास नगरस्य कारगिल युद्ध स्मारक स्थाने संसत् कार्याणाम् अल्पसंख्यक कार्याणां च केन्द्रीय मन्त्री किरण रिजिजुः ऑपरेशन विजय इत्यस्य वीर सैनिकेभ्यः हार्दिक श्रद्धाञ्जलिम् अयच्छत्। अस्मिन् अवसरे श्री रिजिजुः 99-उत्तर-90-शततमे वर्षे कारगिल युद्धे भारतीय सैनिकैः कृतस्य त्यागस्य स्मरणं कृतवान्। सममेव सेना कर्मचारिभिः सह संवादं कृतवान्, तेषां समर्पणस्य सेवायाः च गहन प्रशंसां कृतज्ञतां च तेषां प्रति प्रकटितवानिति। एतेषां राष्ट्रनायकानां सम्मानस्य महत्त्वं बोधयन् श्री रिजिजुः अवदत् यत् तेषां दत्तैः प्राणैः राष्ट्रं शान्तिपूर्वकं विद्यते। अद्य दक्षिण गुजरातस्य सूरत भरूच नर्मदा जनपदानां केषुचित् भागेषु भीषण वृष्टिरभवत्। विगते होराद्वये सूरतस्य उमरपाड़ा क्षेत्रे 10 परिमिता सर्वाधिका वृष्टिः सञ्जाता। गरुडेश्वर टीकलवाड़ा नटरंग क्षेत्रेष्वपि प्रभातकाले अतिवृष्टिरभवत्। राज्ये अधुना पर्यन्तम् अनुमानितायाः वृष्ट्याः अधिका वृष्टिः सञ्जाता। अद्य प्रातः काले मियामी नगरस्य हार्ड रॉक क्रीडाङ्गणे कोलंबिया देशं 1-0 इत्यन्तरालेन पराजित्य अर्जेंटीना देशः क्रमशः द्वितीयं कोपा अमेरिका चैंपियनशिप इति प्रतियोगितां जितवान् इति वार्ताः।